अथ 16अधिकशततमः सर्गः। एवमुक्ता तु वैदेही परुषम् रोमहर्षणम् राघवेण सरोषेण श्रुत्वा प्रव्यथिताभवत्। सा तदा श्रुतपूर्वम् हि जने महति मैथिली श्रुत्वा भर्तुर्वचो घोरम् लज्जयावनताभवत्। प्रविशन्तीव गात्राणि स्वानि सा जनकात्मजा वाक्षरैस्तैः सशल्येव भृशमश्रूण्यवर्तयत्। ततो बाष्पपरिक्लिन्नम् प्रमार्जन्ती स्वमाननम् शनैर्गद्गदया वाचा भर्तारमिदमब्रवीत्। किम् मामसदृशम् वाक्यमीदृशम् श्रोत्रदारुणम् रूक्षम् श्रावयसे वीर प्राकृतः प्राकृतामिव। न तथास्मि महाबाहो यथा मामवगच्छसि प्रत्ययम् गच्छ मे स्वेन चारित्रेणैव ते शपे। पृथक् स्त्रीणाम् प्रचारेण जातिम् त्वम् परिशङ्कसे परित्यजैनाम् शङ्काम् तु यदि तेऽहम् परीक्षिता। यदहम् गात्रसंस्पर्शम् गतास्मि विवशा प्रभो कामकारो न मे तत्र दैवम् तत्रापराध्यति। मदधीनम् तु यत्तन्मे हृदयम् त्वयि वर्तते पराधीनेषु गात्रेषु किम् करिष्याम्यनीश्वरी। सह संवृद्धभावेन संसर्गेण च मानदा यदि तेऽहम् न विज्ञाता हता तेनास्मि शाश्वतम्। प्रेषितस्ते महावीरो हनुमानवलोककः लङ्कास्थाहम् त्वया राजन् किम् तदा न विसर्जिता। प्रत्यक्षम् वानरस्यास्य तद्वाक्यसमनन्तरम् त्वया सन्त्यक्तया वीरत्यक्तम् स्याज्जीवितम् मया। न वृथा ते श्रमोऽयम् स्यात् संशयेऽन्यस्य जीवितम्। सुहृज्जनपरिक्लेशो न चायम् विफलस्तव त्वया तु नृपशार्दूलरोषमेवानुवर्तत। लघुनेव मनुष्येण स्त्रीत्वमेव पुरस्कृतम् अपदेशो मे जनकान्नोत्पत्तिर्वसुधातलात्। मम वृत्तम् च वृत्तज्ञ बहुतेन पुरस्कृतम् न प्रमाणीकृतः पाणिर्बाल्ये मम निपीडितः। मम भक्तिश्च शीलम् च सर्वम् ते पृष्ठतः कृतम् इति ब्रुवन्ती रुदती बाष्पगद्गदभाषिणी। उवाच लक्ष्मणम् सीता दीनम् ध्यानपरायणम् चिताम् मे कुरु सौमित्रे व्यसनस्यास्य भेषजम्। मिथ्यापवादोपहता नाहम् जीवितुमुत्सहे अप्रीतेन गुणैर्भर्त्रा त्यक्ता याजनसंसदि। या क्षमा मे गतिर्गन्तुम् प्रवेक्ष्येह व्यवाहनम्। एवमुक्तस्तु वैदेह्या लक्ष्मणः परवीरः अमर्षवशमापन्नो राघवम् समुदैक्षत। स विज्ञाय मनश्छन्दम् रामस्याकारसूचितम् चिताम् चकार सौमित्रिर्मते रामस्य वीर्यवान्। न हि रामम् तदा कश्चित् कालान्तकयमोपमम् अनुनेतुमथो वक्तुम् द्रष्टुम् वाप्यशकत् सुहृत्। अधोमुखम् स्थितम् रामम् ततः कृत्वा प्रदक्षिणम् उपावर्तत वैदेही दीप्यमानम् हुताशनम्। प्रणम्य दैवतेभ्यश्च ब्राह्मणेभ्यश्च मैथिली बद्धाञ्जलिपुटा चेदमुवाचाग्निसमीपतः। यथा मे हृदयम् नित्यम् नापसर्पति राघवात् तथा लोकस्य साक्षी माम् सर्वतः पातु पावकः। यथा माम् शुद्धचारित्राम् दुष्टान् जानाति राघवः तथा लोकस्य साक्षी माम् सर्वतः पातु पावकः। कर्मणा मनसा वाचा यथा नातिचराम्यहम् राघवम् सर्वधर्मज्ञम् तथा माम् पातु पावकः। आदित्यो भगवान् वायुर्दिशश्चन्द्रस्तथैव च अहश्चापि तथा सन्ध्ये रात्रिश्च पृथिवी तथा। यथान्येऽपि विजानन्ति तथा चारित्रसंयुता। एवमुक्त्वा तु वैदेही परिक्रम्य हुताशनम् विवेशज्वलनम् दीप्तम् निःशङ्केनान्तरात्मना। जनश्च सुमहांस्तत्र बालवृद्धसमाकुलः ददर्श मैथिलीम् दीप्ताम् प्रविशन्तीम् हुताशनम्।
सा तप्तनवहेमाभा तप्तकाञ्चनभूषणा पपातज्वलनम् दीप्तम् सर्वलोकस्य सन्निधौ ददृशुस्ताम् विशालाक्षीम् पतन्तीम् हव्यवाहनम् सीताम् सर्वाणि रूपाणि रुक्मवेदिनिभाम् तदा ददृशुस्ताम् महाभागाम् प्रविशन्तीम् हुताशनम् ऋषयो देवगन्धर्वा यज्ञे पूर्णाहुतिमिव प्रचुक्रुषुस्त्रियः सर्वास्ताम् दृष्ट्वा हव्यवाहने पतन्तीम् संस्कृताम् मन्त्रैर्वसोर्धारामिवाध्वरे ददृशुस्ताम् त्रयो लोका देवगन्धर्वदानवाः शप्ताम् पतन्तीम् निरये त्रिदिवाद्देवतामिव तस्यामग्निम् विशन्त्याम् तु हाहेति विपुलस्वनः रक्षसाम् वानराणाम् च सम्बभूवाद्भुतोपमः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 16अधिकशततमः सर्गः।